श्रीगुरुभ्यो नमः। हरिः ओम्। गणानां त्वा गणपतिगुं हवामहे कविं कवीनाम् मुभमश्रवस्तमं ज्येष्ठराजं ब्रह्मणस्पतानः शृण्वन्नोतिभिः सेदसादनम् प्रणो देवी सरस्वती वाचेभिर्वाजिनीवती धीनामवित्रयवतु गणेशाय नमः सरस्वत्यै नमः श्रीगुरुभ्यो नमः। हरिः ओम्। ॐ भ्रातरग्निं भ्रातरिन्द्रगं हवामहे भ्रातर्मित्रावरुणः भ्रातरश्विनः भ्रातर्द्युतं भूषणं ब्रह्मणस्पतिं भ्रातः सोममुदरुद्रगं हुवेम भ्रातर्जितभगमुग्रगं हुवेम वयं पुत्रमदितेर्ह्यो विदर्थात् आर्द्रश्चिद्ध्यं मन्यमानस्तुरश्चित् राजा चिद्ध्यं भगं भक्षेभ्यः भगः प्रणयधर्मकः सत्यराजः हेमान्धियमुदपदन्नः भगः प्रणोजनयुगो विरश्वैः भगः प्रर्वर्धवन्तस्यामः उथेदानीं भगवन्तस्यामः उथ प्रबुद्धोदमध्येन्नः उतोदिता भगवन् सूर्यश्च वयं देवानागुं सुमतौ श्यामः भग एव भगवागमस्तु देवाः तेन भयं भगवन्तस्यामः तावकः सर्वहिज्यो हवीमि शणो भगपुरहेतापवेह तमद्भरा योषसो नमन्ता दरिघ्रावे वसुषये पदाय अर्वाचेर्नं वसुविदं दहन्नः रसमिवाश्वाभाजिनः वहन्तुरश्वावतेर्गौमथेर्नौशासः वेरमथेर्सदमुच्छन्तु मध्राः घृतं दुहानागं विश्वतप्रवीणाः योऽयं स्वस्तिभिः सदा नः यो माग्नेर्भागिरगुं सन्तपता भागं सुगीर्षति अभागमग्ने तं कुरु मामग्नेर्भागिनं कुरु योपां पुष्पं वेदा पुष्पवान् भ्रजावान् पशुमान् भवति चन्द्रमा वा अभां पुष्पं पुष्पवान् भ्रजावान् पशुमान् भवति भेदा योपामायतनं वेदा आयतनवान् भवति अग्निर्वापामायतनम् आयतनवान् भवति योऽग्निरायतनं वेद आयतनवान् भवति आपो वाग्निरायतनम् आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति वायुर्वापामायतनम् आयतनवान् भवति यो वायोरायतनं वेद आयतनवान् भवति आपो वै वायोरायतनम् आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति असो वै थपन्नपामायतनम् आयतनवान् भवति यो मुष्यतपदायतनं वेद आयतनवान् भवति आपो वा मुष्यतपदायतनम् आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति चन्द्रमा वापामायतनम् आयतनवान् भवति यश्चन्द्रमसायतनं वेद आयतनवान् भवति आपो वै चन्द्रमसायतनम् आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति नक्षत्राणि वापामायतनम् आयतनवान् भवति यो नक्षत्राणामायतनं वेद आयतनवान् भवति आपो वै नक्षत्राणामायतनम् आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति पर्जन्यो वापामायतनम् आयतनवान् भवति यः पर्जन्यस्यायतनं वेद आयतनवान् भवति आपो वै पर्जन्यस्यायतनम्
आयतनवान् भवति एवं भेद योपामायतनं वेद आयतनवान् भवति संवत्सरो वापामायतनम् आयतनवान् भवति यत्संवत्सरस्य आयतनं वेद आयतनवान् भवति आपो वै संवत्सरस्य आयतनम् आयतनवान् भवति एवं भेद योऽप्सुनाभं प्रतिष्ठितां वेद प्रत्येव तिष्ठते राजाधिराजाय प्रसीयसाहिने नमो भयं वै श्रवणाय कुर्महे समे कामान् कामकामाय मह्यम् कामेश्वरो वै श्रवणो ददातु कुबेराय वै श्रवणाय महाराजाय नमः। ओम न कर्मणा न प्रजया धनेन त्यागेनैके अमृतत्वमानशुः परेण नाघं निहितं गुहायां बिभ्राजते तद्यतयो विशन्ति वेदान्तविज्ञानसुनिश्चितार्थात् संन्यासयोगात् यतयः शुद्धसत्त्वाः ते ब्रह्मलोके परान्तकाले परामृतात् परमुच्यन्ते सर्वे दख्रं विभावं परमेश्वबोधं यत्पुण्डरीकं पुरमध्यसर्गस्थं तत्रापि दख्रं गगनं विशोकस्तस्मिन् यदन्तः तदुपासितव्यम् यो वेदादौ स्वरप्रोक्तो वेदान्ते च प्रतिष्ठितः तस्य प्रकृतिलीनस्य यः परः स महेश्वरः सहना भवतु सहनो भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ओम शान्ति शान्ति शान्तिः। यदक्षरपदभ्रष्टं मात्राहीनं यद्भवेत् तत्सर्वं संवदां देवनारायणि नमोऽस्तुते। विसर्गबिन्दुमात्राणि पदपादाक्षराणि च न्यूनानि चातिरिक्तानि समस्वसा ईश्वरः अपराधः सहस्राणि क्रियन्ते हर्निशं मयः दासो हि विधिमा मत्वा समस्वसा ईश्वरः अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्षसा ईश्वरः। हरिः ओं दत्तत्रे साईश्वरार्पणमस्तु। श्रीगुरुभ्यो नमः। हरिः ओम्। जय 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 हे गजानन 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 गजानन हे गजवदन पार्वती नंदन गजानन पार्वती नंदन गजानन पशुपति तनया गजानन पशुपति तनया गजानन आदिपूज्य देव गजानन आदिपूज्य देव गजानन आदिपूज्य देव गजानन
शंभो महादेव राम
समस्तलोका सुखिनो भवन्तु। शान्ति शान्ति शान्ति। जय बोलो भगवान श्री सत्य साई बाबा जी की।